ओम भंडासुरविनाशिन्यै नमः ओम रेणुपुत्र्यै नमः ओम महामायायै नमः ओम ब्रह्मण्यै नमः ओम भ्रमराम्बिकायै नमः ओम ज्वालामुख्यै नमः ओम भद्रकाल्यै नमः ओम बगलायै नमः ओम शत्रुनाशिन्यै नमः ओम इंद्राग्न्यै नमः ओम इंद्रपूज्यायै नमः ओम गुहमात्रे नमः ओम गुणेश्वर्यै नमः ओम वज्रबाधरायै नमः ओम देव्यै नमः ओम जिह्वामुग्रधारिण्यै नमः ओम भक्तानन्दकर्यै नमः ओम देव्यै नमः ओम बगलायै नमः ओम परमेश्वर्यै नमः ओम ऐं ह्रीं श्रीं ओम श्रीं बगलां हितोस्तानां वाचं मुखं बलं स्तम्भाय जिह्वां कीलय बुद्धिं विनाशय श्रीं ओम स्वाहा ृतविश्वदेवैः अहम् मित्रावरुणो भाविभर्म्यहमिन्द्राग्नि अहमश्विनो भा अहम् सोममानसम् विभर्म्यहम् त्वष्टारहुतभूषणम् भगम् अहम् दधामि द्रविणम् हविष्पदे सुप्राव्ये यजमानाय सुन्वते अहम् राष्ट्री सङ्गमनी वसूनाम् विदुषी प्रथमा यज्ञियानाम् ताम्मा देवाव्यदुःपुरुत्रा भूरिस्थात्राम् भूर्या वेशयन्तीम् मया सोऽन्नवत्तियो विपश्यति यः प्राणिति यैम् शृणोच्युक्तम् अमन्तवोमान्तौ पक्षीयम् तिष्ठृत श्रद्धिवन्ते वदामि अहमेव स्वयमिदम् वदामि जुष्टम् देवेभिः ऋतमानुषेभिः यम् कामयेदम् तमुग्रम् कृणोमिदम् ब्रह्माणम् तमृषिम् तम् सुमेधाम् अहम् रुद्राय नौरातरोमि ब्रह्मद्विषे शरदेहन्तवाहु अहञ्जनाय समदम् कृणोम्यहञ्जावाः पृथिवीयाविवेश अहम् सुमे पितरवस्य मूर्धन्मयो निरप्स्वा अन्तः समुद्रे ततो वितिष्ठे भुवनादिश्रोतामूञ्जाम् वष्पणोपस्पृशामि अहमेव वातैव प्रवाहाम्यारभमाना भुवनानि विश्वा परो दिवापरयेना पृथिव्यै तावती महिना सम्बभूव ओम शान्ति शान्ति शान्तिः सततमूलकरे जय देवि जय देवि जय पीताम्बरधारिणि जय सुखदेव वरदे मातर्जय सुखदेव वरदे पाञ्जलनीय